पंचहूतः प्रत्यशृणोतु दशहूतो हवैनामैषः एतन्दशहोतगोसन्तौ दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता सप्तमगुहूतः प्रत्यशृणोतु सप्तहूतो भवतु सप्तहूतो हवैनामैषः वा एतगुं सप्तहूतगुं सन्तं सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठगुंहूतः प्रत्यशृणोतु षड्भूतो भवतु षड्भूतो हवैनामैषः एतगुं षड्भूतगुं सन्तौ षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुहूतः प्रत्यशृणोतु पंचहूतो भवतु पञ्चभूतो हवैनामैषः वा एतं पञ्चहूतगुं सन्तं पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै चतुर्थगुंहूतः प्रत्यशृणोतु चतुर्हूतो भवतु चतुर्हूतो हवैनामैषः एतगुं चतुर्हूतगुं सन्तौ चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः समब्रवीत् तम्मै मेनेदिष्टगुंहूतः प्रत्यश्रौषे वयैनानाख्यातार इति स्वान्नुहैनागुश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रूषुः पुत्राणागुं हृद्यतमः निर्दिष्टो हृद्यतमः निर्दिष्टो ब्रह्मणो भवति एवं वेद ॐ सत्यज्ञानसुखस्वरूपममलं क्षेराद्रिमध्यस्थितं योगारूढमति प्रसन्नवदनं भूषा सहस्रोज्ज्वलं त्र्यक्षं चक्रपिनाकसाभजगरान् बिभ्राणवर्कच्छविं क्षत्रिभूतफणीन्द्रबिन्दुधवलं लक्ष्मीनृसिंहं भजे। जय नरसिंह जय नरसिंह जय नरसिंह जय नरसिंह जय नरसिंह जय नरसिंह देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशमूर्जन्दुहोना धेनुर्वागस्मानुपसुष्टुतैतु अयं मुहूर्तः सुमुहूर्तोऽस्तु क्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुहूतः प्रत्यशृणोतु पंचहूतो भवतु पञ्चभूतो हवैनामैषः वा एतं पञ्चहूतगुं सन्तं पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै భజంత్రీలు వాద్యం హలో ఓం స్వస్తి నామిమేతామశ్వినా భగస్వస్తి దేవ్యతిరనర్వణః స్వస్తి పూషా అశుభో దదాతు న స్వస్తి ద్యావా పృథివీ సుచేతులా వాయుముపప్రవామహే సోమో స్వస్తి భువనస్య యస్పతిః బృహస్పతిం సర్వగణం స్వస్తయే స్వస్తయా